வேதசாரமான தைத்திரியோபனிஷத்தில் 4வது அத்தியாயம் நாராயணவல்லி உபனிஷத்திலிருந்து முக்கியமான மந்திரங்களை சொல்லப் போகிறோம். ஓம் ஸ்ரீ குருப்யோ நமஹ. ஹரே ஓம். சஹனா பவது சஹனௌ புனக்து சஹ வீர்யங்கரவாவஹை तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्तिः शान्तिः शान्तिः. पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात्. तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्. तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्. तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्. वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. वज्रनखाय विद्महे तीक्ष्णदग्धष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्. भास्कराय विद्महे महद्विजिकराय धीमहि तन्नो आदित्यः प्रचोदयात्. वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात्. कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्. सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगं हरतु मे पापं दूर्वा दुःस्वप्ननाशिनी. काण्डात् परोहन्ति परुषः परुषः परी देवानो दूर्वे प्रतनु सहस्रेण शतेन च. या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेम हविषा वयम्. अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे. भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेन कृष्णेन शतबाहुना. मृत्तिके हन मे पापै यन्मया दुष्कृतं कृतम्. मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता. मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम्. मृत्तिके प्रतिष्ठिते सर्वं तन्मे नृणुत मृत्तिके. तया हतेन पापेन गच्छामि परमां गतिम्. यत इन्द्रभयामहे ततो नो अभयम् कृधि. मघवं षड्ढितवतन्न ऊतजे विद्विषो विमृधो जहि. स्वस्तिरा विशस्पतिर्वृत्रः विमृधो वशी. वशेन्द्रः पुरजेतु न स्वस्तिता अभयङ्करः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः. स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु. आपान्तमन्युस्त्रिफलप्रभर्माधुनिष्यमि वाञ्छरुमागम् रजीषी. सोमो विश्वान्यतसावनानि नार्वा इन्द्रम् प्रतिमानानि देभुः. ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेन आवह. स बुद्ध्या उपमा अस्य विष्ठा सतश्च जोनिमहतश्च विवः. स्योना पृथिविभवा वृक्षरा निवेशनी यच्छानः शर्म सप्रथाः. गन्धद्वारान्दुराधर्हान् नित्यपुष्टाङ्करीषिणी. ईश्वरीकुम् सर्वभूतानाम् तामिहो बह्वजे श्रियम्. श्रीः
लक्ष्मीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखावै देवाश्छन्दोभिरिमान् लोकाननपजय्यमभ्यजयन् महागम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि स्वमानज्ञः स्वर्णम् गृणहिर्ब्रह्मणस्पते कक्षीवन्तम् य औषिजम् शरीरम् यज्ञशमलम् कुसीदम् तस्मिन् सीदतु योऽस्मान् द्वेष्टि शरणम् पवित्रम् विततम् पुराणम् येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अपि पाप्मानमरातिम् तरेम सजोषा इन्द्रसगणो मरुद्भिः सोमम् विववृत्रहम् शूरविद्वान् जहिषत्तोगम् रममृदोऽनुदस्वाथाभयम् गृणहि विश्वतो नः सुमित्रा न आपओषधयः सन्तु दुर्मित्रास्तस्मै भूयातुर्योऽस्मान् द्वेष्टयम् च वयम् द्विष्मः आपोहिष्ठामयो भुवस्तानपूर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा जनः हिरण्यशङ्गम् वरुणम् प्रपद्ये तीर्थम् मे देहि याचितः यन्मया भुक्तमसाधूनाम् पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतम् कृतम् तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदपाम् क्रूरम् यदमेभ्यम् यदशान्तम् तदपगच्छतात् अध्याशनाददीपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिनाह्यमवर्षतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नागस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलोकता यश्चाप्सु वरुणः स पुनात्मघमर्षणः इमम् मे गङ्गे यमुने सरस्वति सुदुस्त्रिस्तोमकम् सजता परुष्णिया असिग्निया मरुत्वृथे वितस्तयार्जीगीयेषु नुह्या सुषोमया ऋतम् च सत्यम् चाभीद्धात्तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधिसंवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चन्द्रमसौधाता यथा पूर्वमकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो सुवः यत्पृथिव्यागम् रजस्वमान्तरिक्षे विरोधसी हिमागस्तदापो वरुणः पुनात्मघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्मघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयगुम् सर्गश्रुतगुम् सुवः सरः सुवः सगुम् शिशाधि आर्द्रम् ज्वलतिर्ज्योतिरहमस्मि ज्योतिर्ज्वलतिर्ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहम् वाञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णे स्वेनो भ्रूणः गुरुतल्पकः वरुणो पापघमर्षणस्तस्मात् पापात्ममुच्यते रजो भूमिः स्वमागम् रोदयः स्वप्रवदन्ति धीराः आग्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजा भुवनस्य राजा पुषा पवित्रे अधिशानो अव्ये बृहत्सोमो वावृधे सुवान इन्दुः सह नाववतु सह नो भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 हरिः ॐ